श्री नवग्रह कवचम्। शिरो मे पातु मार्तण्डो, कपालं रोहिणीपतिः। मुखमगारकः पातु, कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु, हृदयं भृगुनन्दनः। जठरं च शनिः पातु, जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु, वारः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु, नक्षत्राणि वपुः सदा। अंशराशिः सदा पातु, योगास्य स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु, सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि, लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु, भक्त्या सप्रियतः सुधीः। सचिरायुः सुखी पुत्री, रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं, धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां, सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत्, बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे, कारागारे विशेषतः। यः करे धार्ये नित्यं, भयं तस्य न विद्यते। ब्रह्महत्या सुरापानं, स्तेयं गुर्वगणागमः। सर्वपापः प्रमुच्येत्, कवचस्य च धारणात्। नारी वामभुजे धृत्वा, सुख ऐश्वर्य समन्विता। काकवन्ध्या जन्मवन्ध्या, मृत्वसा च या भवेत्। बृहपत्या जीववसा, कवचस्य प्रसादतः। शिरो मे पातु मार्तण्डो, कपालं रोहिणीपतिः। मुखमगारकः पातु, कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु, हृदयं भृगुनन्दनः। जठरं च शनिः पातु, जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु, वारः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु, नक्षत्राणि वपुः सदा। अंशराशिः सदा पातु, योगास्य स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु, सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि, लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु, भक्त्या सप्रियतः सुधीः। सचिरायुः सुखी पुत्री, रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं, धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां, सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत्, बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे, कारागारे विशेषतः। यः करे धार्ये नित्यं, भयं तस्य न विद्यते। ब्रह्महत्या सुरापानं, स्तेयं गुर्वगणागमः। सर्वपापः प्रमुच्येत्, कवचस्य च धारणात्। नारी वामभुजे धृत्वा, सुख ऐश्वर्य समन्विता। काकवन्ध्या जन्मवन्ध्या, मृत्वसा च या भवेत्। बृहपत्या जीववसा, कवचस्य प्रसादतः। शिरो मे पातु मार्तण्डो, कपालं रोहिणीपतिः। मुखमगारकः पातु, कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु, हृदयं भृगुनन्दनः। जठरं च शनिः पातु, जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु, वारः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु, नक्षत्राणि वपुः सदा। अंशराशिः सदा पातु, योगास्य स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु, सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि, लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्यस्तु, भक्त्या सप्रियतः सुधीः। सचिरायुः सुखी पुत्री, रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं, धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां, सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत्, बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे, कारागारे विशेषतः।
यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुर्वगणागमः सर्वपापः प्रमुच्येत् कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृत्वसा च या भवेत्। बृहपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमगारकः पातु कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशराशिः सदा पातु योगाशैश्वर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सप्रियतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुर्वगणागमः सर्वपापः प्रमुच्येत् कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृत्वसा च या भवेत्। बृहपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमगारकः पातु कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशराशिः सदा पातु योगाशैश्वर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सप्रियतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुर्वगणागमः सर्वपापः प्रमुच्येत् कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृत्वसा च या भवेत्। बृहपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमगारकः पातु कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च। तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशराशिः सदा पातु योगाशैश्वर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सप्रियतः सुधीः।
सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धार्ये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुर्वगणागमः। सर्वपापः प्रमुच्येत् कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता। काकवन्ध्या जन्मवन्ध्या मृत्वसा च या भवेत्। बृहपत्या जीववसा कवचस्य प्रसादतः। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमगारकः पातु कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च। तिथयोष्टो दिशः पान्तु नक्षत्राणि वपुः सदा। अंशराशिः सदा पातु योगाशैश्वर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सप्रियतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धार्ये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुर्वगणागमः। सर्वपापः प्रमुच्येत् कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता। काकवन्ध्या जन्मवन्ध्या मृत्वसा च या भवेत्। बृहपत्या जीववसा कवचस्य प्रसादतः। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमगारकः पातु कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च। तिथयोष्टो दिशः पान्तु नक्षत्राणि वपुः सदा। अंशराशिः सदा पातु योगाशैश्वर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः। अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम्। एतां रक्षां पठेद्यस्तु भक्त्या सप्रियतः सुधीः। सचिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धार्ये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुर्वगणागमः। सर्वपापः प्रमुच्येत् कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता। काकवन्ध्या जन्मवन्ध्या मृत्वसा च या भवेत्। बृहपत्या जीववसा कवचस्य प्रसादतः। शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः। मुखमगारकः पातु कण्ठस्य शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च।
तिथयोष्टो दिशः पान्तु नक्षत्राणि वपुः सदा अंशराशिः सदा पातु योगाशयैस्तैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सप्रियतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रम् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्याम् सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धार्ये नित्यम् भयं तस्य न विद्यते ब्रह्महत्यासुरापानम् स्तेयं गुर्वगणागमः सर्वपापः प्रमुच्येत् कवचस्य च धारणात् नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृत्वसा च या भवेत् बृहपत्या जीववसा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमगारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टो दिशः पान्तु नक्षत्राणि वपुः सदा अंशराशिः सदा पातु योगाशयैस्तैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सप्रियतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रम् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्याम् सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धार्ये नित्यम् भयं तस्य न विद्यते ब्रह्महत्यासुरापानम् स्तेयं गुर्वगणागमः सर्वपापः प्रमुच्येत् कवचस्य च धारणात् नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृत्वसा च या भवेत् बृहपत्या जीववसा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखमगारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वारः सर्वाङ्गमेव च तिथयोष्टो दिशः पान्तु नक्षत्राणि वपुः सदा अंशराशिः सदा पातु योगाशयैस्तैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदः अणिमादीनि सर्वाणि लभते यः पठेद्ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सप्रियतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रम् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्याम् सुरूपां सुमनोहराम् रोगी रोगात् प्रमुच्येत् बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धार्ये नित्यम् भयं तस्य न विद्यते ब्रह्महत्यासुरापानम् स्तेयं गुर्वगणागमः सर्वपापः प्रमुच्येत् कवचस्य च धारणात् नारी वामभुजे धृत्वा सुख ऐश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृत्वसा च या भवेत् बृहपत्या जीववसा कवचस्य प्रसादतः
इति श्रीगृहयामले उत्तरखण्डे नवग्रहकवचं श्रीनवग्रहाणार्पणमस्तु। ॐ श्रीनवग्रहाय नमः।